नमः सर्वेभ्यः। भाषापाकः द्वितीयः इति वर्गस्य अद्य चतुर्थः पाठः। प्रारम्भे वन्दनम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्य पुस्तकस्य प्रकरणानां ये 12 गणाः कृताः सन्ति तत्र आदिमः गणः धातुप्रयोगः इत्यस्य अध्ययनम् इदानीं प्रचलत् अस्ति। अस्य इतोपि 4 पाठाः अवशिष्टाः। अद्य एतेषां सर्वेषाम् अध्ययनं करिष्यामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 69-शततमः पाठः क्रम इति धातोः रूपाणि इति। तत्र धातुपाठं पश्यामः। तत्र च क्रम इति धातुः दृश्यते चेत् भ्वादिगणस्य अयं धातुः क्रमुपादविक्षेपे टु स्टेप् टु वाक् इत्यस्मिन् अर्थे अयं धातुः अत्र दत्तः अस्ति। अस्य धातोः रूपाणि पश्यामश्चेत् तत्र परस्मैपदे क्रामति तथा क्राम्यति इति रूपद्वयं दृश्यते। तत्र क्रमति इति नास्ति। अपि च आत्मनेपदे क्रमते तथा क्रम्यते इति रूपद्वयं दृश्यते। एतानि सर्वाणि 4 रूपाणि कथं सिद्ध्यन्ति अस्मिन् विषये अस्मिन् लेखे चर्चा कृता वर्तते। तत्र क्रमुपादविक्षेपे इति भ्वादिगणस्य धातुः अस्य धातोः कर्तरि परस्मैपदस्य सार्वधातुकलकारेषु लट् लोट् लङ् विधिलिङ् इत्यत्र क्रमः परस्मैपदेषु इति सूत्रेण अकारस्य दीर्घः भवति। क्रामति, क्रामतु, अक्रामत्, क्रामेत् इति उदाहरणानि। आर्धधातुकलकारेषु एतादृशः दीर्घः न भवति। अतः क्रमिता, अक्रमीत्, क्रम्यात् इति अकारघटितानि रूपाणि अन्येषु लकारेषु दृश्यन्ते। अपि च तत्र वा भ्राश भ्राश भ्रमुक् क्रमुक् क्लमुत्रसि त्रुटिलशः इति सूत्रेण विकल्पेन क्रमधातोः श्यन् प्रत्ययः विकरणप्रत्ययस्वरूपेण भवति। इदं सूत्रं विकरणप्रत्ययानाम् आवल्यां विद्यते। आदौ कर्तरि शप्, दिवादिभ्यः श्यन्, वा भ्राश भ्लाश भ्रमुक् क्रमुक् क्लमु त्रसि त्रुटिलशः इत्युक्ते अस्मिन् सूत्रे विद्यमानाः भिन्नाः धातवः येषु क्रम इति धातुः अपि अन्यतमः अस्ति। एते सर्वे धातवः विकल्पेन श्यन् इति विकरणप्रत्ययम् अपि स्वीकुर्वन्ति इति अस्य अर्थः। शन् प्रत्ययः यदा स्वीक्रियते तदा चतुर्थगणसदृशानि रूपाणि भवन्ति। अतः क्राम्यति, क्राम्यतु, अक्राम्यत्, क्राम्येत इति एतेषाम् एव 4 लकाराणाम् उदाहरणानि अत्र दत्तानि सन्ति। आर्धधातुकलकारेषु तु विकरणप्रत्ययः नैव विधीयते। अतः तेषाम् उदाहरणानि अपि अत्र न सन्ति। अस्य कः अर्थः इति चेत् परस्मैपदे केवलं क्रामति तथा क्राम्यति इत्येव रूपं भवति। क्रमति इति रूपं तत्र असाधु। अत एव अतिक्रमति इति अपि रूपं
अनुचितम् एव ज्ञेयम्। अतिक्रामति इति वक्तुं शक्नुमः, अतिक्राम्यति इति अपि वक्तुं शक्नुमः, परन्तु अतिक्रमति इति रूपं नैव प्रयोक्तव्यम् इति अत्र अस्मिन् लेखे स्पष्टीकृतमस्ति। अपि च तत्र धातुपाठे परस्मैपदिरूपैः सह आत्मनेपदस्य रूपाणि अपि दत्तानि वर्तन्ते। धातुपाठे क्रम इति धातुः परस्मैपदी पाठितः अस्ति, तथापि सूत्रपाठे अनुपसर्गाद्वा इति किञ्चन सूत्रं विद्यते। अनेन सूत्रेण उपसर्गं विना, अनुपसर्गात् उपसर्गं विना यत्र क्रमधातोः प्रयोगः भवति तत्र तस्य आत्मनेपदस्य प्रत्ययाः अपि भवितुम् अर्हन्ति इति निर्दिष्टम् अस्ति। अतः उपसर्गं विना क्रमधातुः यत्र प्रयुज्यते तत्र क्रमते नो चेत् क्रम्यते इति उभयथा रूपाणि भवन्ति। आत्मनेपदस्य रूपेषु अपि विकल्पेन श्यन् प्रत्ययः अवश्यं विधीयते, परन्तु तत्र दीर्घः न भवति, यतः क्रमः परस्मैपदेषु इत्यस्मिन् सूत्रे परस्मैपदेषु इति विशिष्टनिर्देशः कृतः अस्ति। अतः आत्मनेपदस्य रूपाणि किम् इति पृच्छामश्चेत् क्रमते नो चेत् क्रम्यते। परस्मैपदस्य रूपाणि किम् इति वदामश्चेत् क्रामति नो चेत् क्राम्यति। क्रमति इति रूपं परस्मैपदे न प्रयोक्तव्यम्, एवमेव क्रामते इति रूपम् अपि आत्मनेपदे न प्रयोक्तव्यम्। उपधादीर्घः केवलं परस्मैपदे एव भवति, आत्मनेपदे न भवति इति अत्र आशयः। अयमेव सर्वः विषयः भवतां पुस्तके 69-शततमे लेखे पाठितः अस्ति। अत्रैव अस्य लेखस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 70-अधिकशततमः पाठः क्रम इति धातोः कुत्र आत्मनेपदं भवति, कुत्र परस्मैपदं भवति इत्यस्मिन् विषये सूत्राणां पाठनं करोति। तत्र अष्टाध्याय्यां प्रथमाध्यायस्य तृतीयपादे धातूनां पदनिर्णयप्रकरणं विद्यते। अनुदात्तङित आत्मनेपदम् अत्र आत्मनेपदप्रकरणस्य प्रारम्भः भवति। अस्मात् सूत्रात् अग्रे प्रथमाध्यायस्य तृतीयपादस्य अन्तपर्यन्तम् आदौ आत्मनेपदप्रकरणं, तदनन्तरम् उभयपदप्रकरणं, तदनन्तरं परस्मैपदप्रकरणं पाठितं वर्तते। अस्मिन् प्रकरणे विद्यमानानि बहूनि सूत्राणि आहत्य 6 सूत्राणि केवलं क्रम इति धातोः पदस्य विषये भिन्नान् नियमान् स्पष्टीकुर्वन्ति। एतेषाम् एव सर्वेषां सूत्राणाम् अत्र अस्मिन् लेखे अध्ययनं कुर्मः। तत्र प्रथमाध्यायस्य तृतीयपादस्य 38तमं सूत्रं वृत्तिसर्गतायनेषु क्रमः इत्यस्मात् आरभ्य उपपराभ्याम् आङ् उद्गमने, वेः पादविहरणे, प्रोपाभ्यां समर्थाभ्यां तथा च अन्तिमं सूत्रम् अनुपसर्गाद्वा
इत्येतेषु षट्सु सूत्रेषु क्रमधातोः आत्मनेपदं कथं भवति इति नियमाः प्रोक्ताः सन्ति। क्रम इति धातुः धातुपाठे केवलं परस्मैपदरूपेण एव पाठ्यते, परन्तु एतैः भिन्नैः सूत्रैः वृत्तिसर्गतायनेषु क्रमः इत्यस्मादारभ्य अनुपसर्गाद्वा इत्येतैः सूत्रैः अस्मात् धातोः आत्मनेपदस्य अपि प्रत्ययाः भवन्ति इति अत्र आशयः। तत्र एतेषां सर्वेषां सूत्राणाम् एकवाक्येन अर्थः तथा च एतेषां सर्वेषाम् उदाहरणानि भवतां पुस्तके दत्तानि सन्ति, अतः परीक्षायाः कृते अपि एतद् ज्ञानम् आवश्यकम्। तत्र क्रमेण सूत्राणि झटिति पश्यामः। सूत्रक्रमे प्रथमं सूत्रं वृत्तिसर्गतायनेषु त्रयः शब्दाः वर्तन्ते। वृत्तिसर्गतायनेषु क्रमः इत्युक्ते क्रम इति धातोः आत्मनेपदस्य प्रत्ययाः एव भवन्ति। मूलरूपेण परस्मैपदमिति उक्तमस्ति, तद् बाधित्वा आत्मनेपदस्य प्रत्ययाः अत्र विधीयन्ते। वृत्तिः इत्युक्ते निरन्तरता, कंटिन्यूटी, अप्रतिबन्धता इति अर्थः। यथा रुचि बुद्धिः क्रमते। Somebody, a student of Veda, for example, continuously keeps on studying the Vedas, the Rik, the Ruchas of the Vedas. His intellect, his brain does not stop, does not get tired because of continuous study. अप्रतिबन्धरूपेण, निरन्तररूपेण अत्र रुचि बुद्धिः क्रमते। अस्माकं कृते किं वदामः? प्रायेण व्याकरणे बुद्धिः क्रमते। दिने दिने रात्रौ रात्रौ सर्वत्र व्याकरणस्यैव पठनं कुर्मः। व्याकरणे बुद्धिः क्रमते, न प्रतिहन्यते इति अर्थः। द्वितीयः शब्दः सर्गः, उत्साहः, एक्सैटमेंट इति अत्र आशयः। छात्रः अध्ययनाय क्रमते। छात्रस्य मनसि अध्ययनस्य कृते उत्साहः अस्ति। छात्रः अध्ययनाय क्रमते, उत्सहते इति आशयः। अत्र कारकप्रकरणस्य नियमान् अनुसृत्य तादर्थे चतुर्थी वक्तव्या इति वार्तिकम् अनुसृत्य चतुर्थी विभक्ति प्रयुक्ता अस्ति। तस्मिन् विषये इदानीं चर्चा न आवश्यकी, केवलम् इदम् उदाहरणं स्मरणे स्थापनीयं। छात्रः अध्ययनाय क्रमते। तृतीयः तायनम् इति अर्थः। एलाबोरेशन, एक्सपेंशन, विस्तरः इति अस्य अर्थः। अस्मिन् ग्रन्थे शास्त्राणि क्रमन्ते। सर्वेषां शास्त्राणां विस्तरेण ऊहः अस्मिन् ग्रन्थे कृतः अस्ति इति आशयः। अनेन प्रकारेण अस्य सूत्रस्य एतानि भिन्नानि उदाहरणानि, एतेषु सर्वेषु अपि उदाहरणेषु क्रमधातोः केवलम् आत्मनेपदस्य प्रत्ययाः एव भवन्ति। रुचि बुद्धिः क्रामति नो चेत् क्राम्यति इति न वक्तव्यम्। केवलम् आत्मनेपदस्य प्रत्ययाः एव प्रयोक्तव्याः इति अत्र प्रथमं सूत्रं। वृत्तिसर्गतायनेषु क्रमः। तत्र सूत्रक्रमे विद्यमानम् अग्रिमं सूत्रम् उपपराभ्याम् इति। उप तथा परा इति द्वयोः उपसर्गयोः उपस्थितौ अपि एतेषु एव सर्वेषु अर्थेषु आत्मनेपदं भवति
इति आशयः। वृत्तिः, सर्गः, तायनम् एतेषु त्रिषु एव अर्थेषु ये पूर्वस्मिन् सूत्रे उक्ताः वर्तन्ते, एतेषु अर्थेषु उपसर्गपूर्वकः क्रमधातुः, परा उपसर्गपूर्वकः क्रमधातुः इत्येताभ्याम् अपि आत्मनेपदस्यैव प्रत्ययाः भवन्ति। रुचि, बुद्धिः उपक्रमते, छात्रः अध्ययनाय पराक्रमते इति अपि तस्मिन्नेव अर्थे रूपाणि प्रयोक्तुं शक्यन्ते इति अर्थः। उपपराभ्याम् इति विशिष्टरूपेण द्वयोः उपसर्गयोः निर्देशः कृतः अस्ति। अतः अन्येषाम् उपसर्गाणां विषये यथा परि, प्र इत्येतेषाम् अन्येषाम् उपसर्गाणां विषये अस्य सूत्रस्य प्रसक्तिः न वर्तते। अतः सम इति उपसर्गः भवति चेत् तत्र परस्मैपदमेव प्रयोक्तव्यं। सङ्क्रामति, परिक्रामति इत्येतानि उदाहरणानि। अनेन प्रकारेण अत्र द्वितीयस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। तृतीयं सूत्रम् आङ् उद्गमने। उद्गमनं टु रैस्, तत्र ज्योतिरुद्गमन इति वाच्यम् इति वार्तिककारेण किञ्चन वार्तिकम् अपि स्थापितम् अस्ति। इत्युक्ते उद्गमन, रैसिङ्ग् इति विषयः केवलं प्लानेटरी बॉडीज, द प्लैनेट्स एंड स्टार्स एंड कॉन्स्टलेशंस इत्येतेषां कृते एव प्रयोक्तव्यः इति अस्य अर्थः। उद्गमन टु रैस् इति अर्थः यत्र क्रमधातुना आङ् उपसर्गस्य उपस्थितौ प्रयुज्यते, निर्दिश्यते, तत्र आत्मनेपदस्य प्रत्ययाः भवन्ति इति आशयः। ग्रहतारकाणाम् उद्गमनम् इत्युक्ते उपरि गमनम्, अस्मिन् अर्थे आङ् उपसर्गपूर्वकात् क्रमधातोः आत्मनेपदस्यैव प्रत्ययाः भवन्ति। सूर्यः खे आक्रमते, द सन् रैसेस्, चन्द्रमाः आक्रमते। अन्यत् किमपि अस्ति, धूमः यथा, that will also go up, परन्तु तस्य विषये आक्रामति नो चेत् आक्राम्यति इत्येव वक्तव्यम्। परस्मैपदस्य रूपेषु दीर्घः भवति, अतः आक्रामति इति धूमः आक्रामति इत्यत्र वक्तव्यम्। ज्योतिः इत्युक्ते आकाशे विद्यमानः ग्रहगोलादिपदार्थः सः अस्ति चेत् ग्रहतारकाणाम् उद्गमनम् अस्मिन् अर्थे तु सूर्यः खे आक्रमते इति उचितं रूपम्, उचितं वाक्यम्। तत्र अग्रिमं सूत्रमस्ति वेः पादविहरणे। पादविहरणम् इत्युक्ते पद्भ्यां विहरणं, पद्भ्यां चलनं, शकटं विना चलनम्। अस्मिन् अर्थे वेहे इत्युक्ते वि उपसर्गः यत्र प्रयुज्यते तत्र क्रम इति धातोः आत्मनेपदस्य एव प्रत्ययाः भवन्ति। अतः अश्वः विक्रमते, चलति, द हॉर्स रन्स और वॉक्स इति आशयः। अत्र वि उपसर्गपूर्वकात् क्रमधातुः पद्भ्यां चलनम् इत्यस्मिन् अर्थे प्रयुक्तः अस्ति। अतः अत्र आत्मनेपदस्य प्रत्ययाः भवन्ति। अश्वः विक्रमते इति अत्र उदाहरणम्। वि उपसर्गपूर्वकः क्रमधातुः अन्येषु अपि अर्थेषु प्रयोक्तुं शक्यते, यथा टु ब्रेक् अपार्ट्, अस्मिन् अर्थे अपि वि उपसर्गपूर्वकः क्रमधातुः प्रयुक्तः दृश्यते।
तत्र तु पादविहरणम् इति अर्थः नास्ति, अतः तत्र अस्य सूत्रस्य प्रसक्तिः न वर्तते, अतः तत्र परस्मैपदमेव प्रयोक्तव्यम्। यथा अजिनसन्धिः विक्रामति। अजिनसन्धिः, the belt of your shoe or sandal or whatever footwear, it breaks apart, so it probably moves out of the platform. अजिनसन्धिः विक्रामति, पादरक्षणस्य बन्धः द्विधा भवति, तत्र परस्मैपदमेव प्रयोक्तव्यम्। अग्रिमं सूत्रं प्रोपाभ्यां समर्थाभ्याम् इति। अत्र अपि प्र तथा उप इति उपसर्गयोः उपस्थितौ क्रमधातोः आत्मनेपदस्य प्रत्ययाः उक्ताः वर्तन्ते समर्थाभ्याम् इत्युक्ते क्रियायाः प्रारम्भः अस्मिन् अर्थे। यत्र कस्याः अपि क्रियायाः प्रारम्भः भवति इति निर्देशः करणीयः, तत्र क्रमधातोः प्र इति उपसर्गः नो चेत् उप इति उपसर्गः भवति चेत् आत्मनेपदस्य प्रत्ययाः भवन्ति भोक्तुं प्रक्रमते, भोक्तुम् उपक्रमते। भोजनस्य भोजनक्रियायाः प्रारम्भं करोति इति आशयः। अन्येषु अर्थेषु तु यथा योग्यं परस्मैपदस्य प्रत्ययाः एव भवन्ति, यथा पूर्वेद्युः प्रक्रामति, पूर्वस्मिन् दिने गच्छति, तत्र गमनक्रियायाः प्रारम्भः निर्दिष्टः नास्ति, पूर्वस्मिन् एव दिने सः गतवान् अगच्छत् इति निर्देशः क्रियते। अतः अत्र तु सामान्यरूपेण प्रक्रामति इति परस्मैपदस्य रूपमेव प्रयोक्तव्यम्। अन्तिमं सूत्रम् अनुपसर्गाद्वा। एतेषु पञ्चसु सूत्रेषु विशिष्टे अर्थे परस्मैपदं बाधित्वा आत्मनेपदम् उक्तम् अस्ति, परन्तु अनेन अन्तिमसूत्रेण किमुच्यते? अनुपसर्गात् वा। यत्र क्रमधातुः उपसर्गं विना प्रयुज्यते तत्र, तस्मात् विकल्पेन आत्मनेपदस्य प्रत्ययाः भवन्ति। देवदत्तः क्रामति, टाइपिंग मिस्टेक, क्रामति क्रमते वा। आत्मनेपदस्य प्रयोगः भवति चेत् क्रमते, परस्मैपदस्य प्रयोगः भवति चेत् क्रामति। उभयत्र श्यन् प्रत्ययः अपि भवितुमर्हति। देवदत्तः क्राम्यति क्रम्यते वा इति सर्वाणि उदाहरणानि। एतेषु षट्सु सूत्रेषु ये विषयाः उक्ताः सन्ति तान् विहाय अन्यत्र सर्वत्र क्रमधातोः परस्मैपदमेव, अतः संक्रमते, अपक्रमते, अतिक्रमते इत्येतानि सर्वाणि अनुचितानि असाधुरूपाणि सन्ति। अनेन प्रकारेण अस्मिन् लेखे क्रमधातोः कुत्र कुत्र परस्मैपदं बाधित्वा आत्मनेपदं प्रवर्तते इत्यस्मिन् विषये सूत्रैः सह उदाहरणैः च सह चर्चा कृता अस्ति। अत्र युष्माकं पुस्तके विद्यमानस्य 70+ लेखस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 61तमः पाठः दंश इति धातोः विषये रूपाणां किञ्चित्
चिन्तनं करोति। तत्र धातुपाठे दंश टु बैट् इति पश्यामश्चेत् तत्र धातुद्वयं विद्यते। अन्तिमः धातुः तु भाषायाम् इति अस्ति, तत् त्यजामः। परन्तु दंशने टु बैट् इत्यस्मिन् अर्थे दंश इति धातुः भ्वादिगणे विद्यते। दंश इति धातुः चुरादिगणे अपि विद्यते। एतयोः द्वयोः धात्वोः रूपेषु कः भेदः, कथम् एतेषां रूपाणि सिद्ध्यन्ति, अस्मिन् विषये अस्मिन् लेखे चर्चा कृता वर्तते। तत्र भ्वादिगणस्य यः दंश धातुः तस्य विषये सार्वधातुकलकारेषु लट् लकारे लोट् लकारे लङ् लकारे विधिलिङ् लकारे दंश संज स्वञ्जां शपि इति सूत्रेण उपधानकारस्य लोपः भवति। दंश शप् प्रथमगणस्य विकरणप्रत्ययः, तिप् इत्यत्र शप इति विकरणस्य उपस्थितौ उपधानकारस्य लोपे कृते दश ति दशति इति नकारं विना एव अन्तिमं रूपं सिद्ध्यति। अनेनैव प्रकारेण लोट् लकारस्य दशतु, लङ् लकारस्य अदशत्, विधिलिङ् लकारस्य दशेत् इति रूपाणि भवन्ति। दंश संज स्वञ्जां शपि इति विशिष्टरूपेण शप् विकरणप्रत्ययस्य निर्देशः कृतः अस्ति। अतः आर्धधातुकलकाराणां विषये इदं सूत्रं न प्रवर्तते। अतः अन्येषु लकारेषु नकारस्य लोपः न भवति। दंष्टा, दंक्षति इत्येतानि रूपाणि सिद्ध्यन्ति। एतत् सर्वं विवरणं दंश इति भ्वादिगणस्य धातोः विषये। दंश इति चुरादिगणस्य यः अन्यः धातुः वर्तते तस्य विषये णिच् प्रत्ययः, यः सामान्यरूपेण चुरादिगणस्य सर्वेभ्यः धातुभ्यः अवश्यं विधीयते, सः णिच् प्रत्ययः केवलं विकल्पेन एव भवति। चुरादिगणस्य यः दंश धातुः, अत्र धातुपाठे अपि पश्यामः, दंश इति चुरादिगणस्य यः धातुः अस्मात् धातोः कुत्रचित् णिच् प्रत्ययः कृतः अस्ति, कुत्रचित् णिच् प्रत्ययः कृतः नास्ति। अस्मात् धातोः णिच् प्रत्ययः केवलं विकल्पेन एव भवति। अत्र अयं धातुः मूलरूपेण इदित् अस्ति। यद्यपि तत्र दंश इति मया लिखितमस्ति, तथापि औपदेशिकरूपे अयम् इदित् धातुः अस्ति। चुरादिगणे विद्यमानानां सर्वेषाम् अपि इदित् धातूनां विषये णिच् प्रत्ययः विकल्पेनैव भवति इति सिद्धान्तः। तं सिद्धान्तम् अनुसृत्य णिच् प्रत्ययः अस्मात् धातोः विकल्पेन भवति। णिच् प्रत्ययः भवति चेत् उत न भवति चेत् उभयपक्षे नकारस्य लोपः न भवति। किमर्थं न भवति इति चेत् नकारस्य लोपः दंश संज स्वञ्जां शपि इति सूत्रेण क्रियते। अस्मिन् सूत्रे ये त्रयः धातवः वर्तन्ते तेषु अवशिष्टौ द्वौ धातु भ्वादिगणस्यैव धातूस्तः। अतः तेषां साहचर्यात् दंश इति धातुः अपि भ्वादिगणस्थः एव स्वीक्रियते। चुरादिगणस्थस्य दंशधातोः अत्र ग्रहणं न भवति इति सिद्धान्तकौमुद्यां स्पष्टीकृतमस्ति। अग्रे अस्मिन् विषये पुनः पश्यामः, परन्तु इदानीं तस्मात् पूर्वं
णिच् प्रत्ययः अत्र भवति चेत् कीदृशानि रूपाणि, णिच् प्रत्ययः न भवति चेत् कीदृशानि रूपाणि इति आदौ पश्यामः। तत्र दशि दंशने इति धातुः चुरादिगणे आकुस्मीयः इत्यस्मिन् अन्तर्गणे स्थापितः विद्यते। तत्र फिल्टर्स् इति अस्ति, तत्र अन्तर्गणः, तत्र प्रथमः एव अन्तर्गणः आकुस्मीयः, तस्य चयनं क्रियते चेत् क्षुरादिगणस्यैव केचन धातवः अस्मिन् अन्तर्गणे समाविष्टाः वर्तन्ते। तत्र आदौ एव दंश दशने नो चेत् दशि दशने इति धातुः स्थापितः अस्ति। अयं धातुः आकुस्मीयः इत्यस्मिन् गणे विद्यते। आकुस्मीयः इति गणस्य कः विशेषः इति चेत् आकुस्मीयाः आत्मनेपदिनः इति किञ्चन गणसूत्रं धातुपाठे पाठितम् अस्ति। आकुस्मीय इत्यस्मिन् अन्तर्गणे पाठिताः सर्वे अपि धातवः आत्मनेपदिनः एव सन्ति। तेभ्यः आत्मनेपदस्य प्रत्ययाः एव भवन्ति इति आशयः। अतः णिच् प्रत्ययः यदा क्रियते तदा आकुस्मीयाः आत्मनेपदिनः इति गणसूत्रेण केवलम् आत्मनेपदस्यैव प्रत्ययाः भवन्ति। अतः दंशयते नो चेत् लोट्लकारे दंशयताम् इत्यादीनि रूपाणि सिद्ध्यन्ति। णिच् प्रत्ययः यत्र न क्रियते तत्र आकुस्मीयाः आत्मनेपदिनः इति सूत्रमपि न प्रवर्तते। अतः णिच् प्रत्ययस्य अभावे केवलं परस्मैपदस्य रूपाणि भवन्ति। तत्रापि अनेन दंशसंज्ञस्वञ्जांशपि अनेन सूत्रेण नकारलोपः न भवति, यतः अत्र दंश इति धातुः केवलं भ्वादिगणस्यैव निर्देशं करोति। अतः णिच् प्रत्ययः अपि न भवति, आत्मनेपदम् अपि न भवति, नकारलोपः अपि न भवति। सामान्यरूपेण दंशति, दंशतु इत्येतानि रूपाणि सिद्ध्यन्ति। अयमेव विषयः सिद्धान्तकौमुद्याम् उपधायाश्च इत्यस्मिन् सूत्रे भट्टोजीदीक्षितैः स्पष्टीकृतः वर्तते। इदित्वात् णिजभावे दंशति। इदित्वात् इत्युक्ते दशि इति धातुः इदित् अस्ति। क्षुरादिगणे विद्यमानाः सर्वेऽपि इदितः धातवः णिच् प्रत्ययं विकल्पेन स्वीकुर्वन्ति। अतः णिच् प्रत्ययस्य अभावे दंशति इति रूपं सिद्ध्यति। तत्र आकुस्मीयाः आत्मनेपदिनः इति कथं न प्रवर्तते इति चेत् आकुस्मीयम् आत्मनेपदं णिच् संयोगेन एव इति व्याख्यातारः। व्याख्यानेषु अयं बिन्दुः स्पष्टीकृतः अस्ति यत् आकुस्मीयाः आत्मनेपदिनः इति वचनं केवलं णिच् प्रत्ययस्य उपस्थितौ एव प्रवर्तते। अतः आकुस्मीयम् आत्मनेपदं णिच् संनियोगेन इति व्याख्यातारः वदन्ति। तत्र दंशति इति रूपे नकारस्य लोपः किमर्थं न क्रियते इति द्वितीयः प्रश्नः आगच्छति चेत् न लोपे साहचर्याद् भ्वादेः एव ग्रहणम्। अस्मिन् सूत्रे संज तथा स्वञ्ज इति धातुद्वयं भ्वादिगणस्यैव धातुद्वयं वर्तते। अतः
तत्संनियोगेन, प्योर्ली बिकॉज ऑफ प्रॉक्सिमिटी, दंश इति धातुः अपि भ्वादिगणस्यैव धातुः अस्ति इति अस्माभिः स्वीकर्तव्यम् इति अत्र आशयः। अतः न लोपे संजि साहचर्यात् भ्वादेः एव ग्रहणम् इति अत्र आशयः। अनेन प्रकारेण दंश इति धातोः भ्वादिगणस्य दशति इति रूपम्, चुरादिगणस्य परस्मैपदे दंशति इति रूपम्, आत्मनेपदे दंशयते इति रूपम् इति त्रीणि रूपाणि भवन्ति। अस्मिन्नेव लेखे अग्रे भ्वादिगणस्य दंशधातोः कानिचन कृदन्तरूपाणि पाठितानि वर्तन्ते। तत्र ल्युट् इत्यस्मिन् प्रत्यये परे दंश इति धातोः दशनम् इति नकारविरहितं रूपं भवति। वस्तुतस्तु ल्युट् प्रत्यये परे नकारलोपस्य किमपि सूत्रं न विद्यते। तथापि धातुपाठे अस्य भ्वादिगणस्य धातोः निर्देशः दंशदशने इति कृतः अस्ति। अतः अस्य धातोः ल्युट् प्रत्यये परे इदमेव रूपं निपातनरूपेण स्वीक्रियते। दशनम् इत्येव अनेन साधुत्वं प्राप्नोति। क्षुरादिगणस्य तु दंशने इत्येव रूपम्, परन्तु भ्वादिगणस्य दशने इति नकारविरहितं रूपम् इति आशयः। तुमुन्, तव्य, तृच् इत्येतेषु प्रत्ययेषु परेषु दंष्टुं, दंष्टव्यं, दंष्ट्रु अनेनैव प्रकारेण अनियर् प्रत्ययस्य दंशनीयम् इति रूपं भवति। क्त, क्तवतु, क्त्वा इत्येतयोः प्रत्यययोः तु अनिदितां हल उपधायाः किङिति इत्यनेन उपधानकारस्य लोपे कृते दष्ट, दष्टवत्, दष्टा इति नकारविरहितानि रूपाणि सिद्ध्यन्ति। अनेन प्रकारेण अस्मिन् लेखे दंश इति धातोः भिन्नानि तिङन्तरूपाणि, कृदन्तरूपाणि च निर्दिष्टानि वर्तन्ते। अत्र भवतां पुस्तके विद्यमानस्य एकषष्ट्याधिकशततमस्य लेखस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः चतुष्षष्ट्यधिकशततमः पाठः गोपयति तथा गोपायति इति द्वयोः शब्दयोः साधुत्वस्य विषये प्रतिपादनं करोति। तत्र आदौ धातुपाठे पश्यामश्चेत् गुप् रक्षणे इति कश्चन धातुः विद्यते। भ्वादिगणे गुपूरक्षणे इति धातुः विद्यते। अस्मात् धातोः नित्यम् आय इति कश्चन प्रत्ययः भवति। विशेषः धातुः अयम्। अस्मात् धातोः यद्यपि अयं धातुः भ्वादिगणस्य धातुः अस्ति, तथापि अस्मात् धातोः नित्यं प्रारम्भे आय इति कश्चन प्रत्ययः विधीयते। गुपूधूपविच्छिपणिपनिभ्य आयः इति सूत्रम्। अनेन सूत्रेण आय इति प्रत्यये कृते गोपाय इति नूतनः धातुः, आतिदेशिकधातुः सिद्ध्यति।
अस्मात् धातोः अग्रे तिङ् प्रत्ययाः भवन्ति गोपायति इति तत्र रूपं सिद्ध्यति रक्षणं करोति इति अर्थः अतः गुप् रक्षणे इति धातोः धातुपाठे गुप् रक्षणे इति धातोः गोपायति इति आकारघटितं रूपं दृश्यते तत्र यद्यपि णिच् प्रत्ययः अस्ति इति मनसि भासते तथापि अत्र णिच् प्रत्ययः नास्ति आय इति कश्चन विशेषः प्रत्ययः गुप् प्लस आय अत्र गुपूधूप विच्छिपणिपनिभ्य आयः इति सूत्रम् अत्र आय इति प्रत्ययः गोपाय इति नूतनः धातुः तस्य अग्रे गोपायति इत्येतानि रूपाणि भवन्ति तथापि साहित्ये कुत्रचित् गोपयति इति अकारघटितं रूपं दृश्यते अकारयुक्तं रूपं दृश्यते गोपयति इति रूपं वर्तते तर्हि इदं रूपं साधु उत असाधु इति प्रश्ने कृते शब्दापशब्दविवेकः इत्यस्मिन् सूत्रे अस्य धातोः अस्य रूपस्य साधुत्वं प्रतिपादितम् अस्ति तत्र चारुदेवशास्त्रिणः अस्य लेखकाः वदन्ति स्वार्थे गुपेः णिच् इति कृत्वा गोपयति इति सुवचम् अस्मात् गुप् इति धातोः स्वार्थे णिच् प्रत्ययं कुर्मः इत्युक्ते णिच् इति प्रत्ययः तत्र संस्थाप्यते परन्तु सः णिच् प्रत्ययः स्वार्थे भवति इत्युक्ते अनेन णिच् प्रत्ययेन प्रेरणार्थकस्य निर्देशः न भवति now this might be completely new to some of you which is okay I will explain it in a few minutes तत्र गुप इति धातोः कथञ्चित् स्वार्थे णिच् प्रत्ययः भवति so you take the gupa dhatu and you add the णिच् pratyaya without changing the meaning तादृशं क्रियते चेत् तत्र अग्रे गोपयति इति रूपं भवितुम् अर्हति इत्युक्ते मूलधातोः यः आय इति प्रत्ययः तत्र करणीयः तस्य स्थाने णिच् इति प्रत्ययः संस्थाप्यते तर्हि गोपयति इति रूपं भवति गुप यथा पाठयति इति भवति पाठायति इति न भवति तथैव गुप इत्यस्मात् णिच् प्रत्यये कृते गोपयति इत्येव रूपं भवेत् इति कथञ्चित् गोपयति इति शब्दस्य साधुत्वं प्रतिपादितं वर्तते तत्र अग्रे कश्चन प्रश्नः अपि उपस्थापितः अस्ति अत्र स्वार्थे णिच् प्रत्ययः कथं भवति so randomly you cannot add any pratyaya anywhere with your whims and fancies it needs to be somehow supported by ashtadhyayi somehow it needs to be justified by scholars so tatra swarthe णिच् pratyayah katham bhavati who gives you the license to ignore aya and add णिच् इति सरलः प्रश्नः तत्र तस्य उत्तरद्वयं दत्तम् अस्ति वाक्यपदीये भर्तृहरिणा कृते वाक्यपदीये निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे निजुच्यते इति काचित् कारिका वर्तते अस्याः कारिकायाः संक्षेपरूपेण अर्थः अयं धातोः सामान्यरूपेण प्रेरणार्थकस्य निर्देशार्थं णिच् प्रत्ययः भवति परन्तु कुत्रचित् प्रेरणार्थः तत्र नैव इष्यते निवृत्त प्रेषण
प्रेषण इत्युक्ते प्रेरणार्थः, निवृत्त that is retired, we are not thinking about it. यत्र प्रेरणार्थः निवृत्तः अस्ति तत्रापि प्राकृते अर्थे मूलः यः अर्थः तस्मिन् अर्थे धातुभ्यः णिच् प्रत्ययः भवितुम् अर्हति इति साक्षात् वाक्यपदीयस्य रचयितः रचयिता भर्तृहरिः तस्मिन् ग्रन्थे प्रतिपादयति। अतः भर्तृहरेः इदं वचनं स्वीकृत्य गुप इति धातोः स्वार्थे णिच् प्रत्ययः अवश्यं सम्भवति इति एकम् उत्तरम्। तत्र अपरं द्वितीयम् अपि किञ्चित् स्पष्टीकरणम् उत्तरं दीयते। तत्र धातुपाठं पश्यामश्चेत् तत्र गुप इति गुपगोपने निन्दायां च इति कश्चन अन्यः धातुः वर्तते। गुप इति भ्वादिगणे एव अस्ति। अयं धातुः गोपने निन्दायां च इत्यस्मिन् अर्थे वर्तते। अत्र अस्य धातोः विषये सिद्धान्तकौमुद्यां कश्चन विशेषः उक्तः अस्ति। अस्य धातोः आदौ रूपाणि पश्यामः, बहु विचित्राणि रूपाणि सन्ति। गुप इति धातोः गुप्तिच्किद्भ्यः सन् इति सूत्रेण स्वार्थे सन् प्रत्यये कृते जुगुप्सते जुगुप्सेते इत्यादीनि रूपाणि सिद्ध्यन्ति। अस्य धातोः सामान्य रूपाणि न भवन्ति, जुगुप्सते जुगुप्सेते इति भिन्नानि रूपाणि सिद्ध्यन्ति। एतेषां रूपाणां विषये सिद्धान्तकौमुद्यां कश्चन विशेषः उक्तः वर्तते। सिद्धान्तकौमुदीकारः किं वदति? एतानि विशेषरूपाणि केवलं गुप इति धातोः निन्दा इत्यस्मिन् अर्थे एव भवन्ति, अन्येषु अर्थेषु न भवन्ति। गुप इति धातोः भिन्नाः अर्थाः, तेषु केवलं निन्दा इत्यस्मिन् अर्थे एव एतानि विशेषरूपाणि भवन्ति इति सिद्धान्तकौमुद्यां दीक्षितस्य आशयः। तर्हि अन्येषु अर्थेषु किं भवति इति प्रश्नः क्रियते चेत् अन्येषु अर्थेषु णिच् प्रत्ययं कृत्वा चुरादिगणसदृशानि रूपाणि भवन्ति इति तत्र उत्तरं भाष्यकारेण नागेशेन अपि अत्र सिद्धान्तकौमुद्यां भट्टोजीदीक्षितेन अपि दत्तम् अस्ति। अतः गुप इति धातोः केवलं निन्दा अस्मिन् अर्थे एव सन् प्रत्यये कृते जुगुप्सते आदीनि रूपाणि सिद्ध्यन्ति। अन्येषु अर्थेषु क्षुरादिगणसदृशानि रूपाणि सिद्ध्यन्ति इति अत्र निर्णयः। अस्यैव स्पष्टीकरणं दातुं तत्र संयङ्गोः इति सूत्रे सिद्धान्तकौमुद्यां भट्टोजीदीक्षितः वदति अर्थान्तरेषु इत्युक्ते निन्दायाम् इति अर्थं त्यक्त्वा अन्येषु अर्थेषु अननुबन्धकाः चुरादयः। अननुबन्धकाः इति अंशम् इदानीं त्यजामः। अर्थान्तरेषु चुरादयः निन्दायाम् इति अर्थं विहाय अन्येषु अर्थेषु अयं धातुः चुरादिगणे यथा धातूनां रूपाणि भवन्ति तथैव प्रवर्तते इति आशयः। अतः अर्थान्तरेषु अननुबन्धकाः चुरादयः इति संयङ्गोः इत्यत्र सिद्धान्तकौमुद्यां विद्यमानं वचनम् अनुसृत्य गुपगोपने इति भ्वादिगणस्य धातुः निन्दाभिन्ने अर्थे स्वार्थे चुरादिगणे स्वीक्रियते
इदानीं चुरादिगणे स्वीक्रियते चेत् तस्मात् णिच् अवश्यं भवति। आय इति प्रत्ययः तु कुपुरक्षणे इत्यस्मात् भिन्नात् धातोः कृतः अस्ति। गुपगोपने इति भिन्नः धातुः, तस्मात् रक्षणे इत्यस्मिन् अर्थे णिच् प्रत्ययः अवश्यं भवति। सो गोपन रक्षण वेरी सिमिलर मीनिंग्स। अतः निन्दाभिन्ने अर्थे इत्युक्ते रक्षणे इत्यस्मिन् अर्थे क्षुरादिगणे स्वीक्रियते, अतः तस्मात् णिच् प्रत्ययः संभवति। अनेन गोपयति इति रूपं सिद्ध्यति। एतादृशं यद्यपि गुपुरक्षणे इति धातोः गोपायति इति आकारघटितं रूपम् एव सामान्यरूपेण प्रयुज्यते, तथापि काव्येषु विद्यमानस्य गोपयति इति अकारघटितस्य रूपस्य अपि अस्मिन् लेखे सिद्धिः प्रदर्शिता वर्तते। अत्र युष्माकं पुस्तके विद्यमानस्य 64,100तमस्य पाठस्य अध्ययनं समाप्तम्। अपि च अत्र अस्माकं गणेषु विद्यमानः प्रथमः गणः धातुप्रयोगः इत्यस्य सर्वेषाम् अपि षोडशानां लेखानाम् अध्ययनं समाप्तम्। So on the screen you can see in today's class we studied 4 chapters shown in yellow. All the remaining gray colored chapters have already been taught. A total of 16 chapters are over. Dhatu prayogaha iti pratamam prakaranam adya samaptam. तत्र एकः प्रश्नः अस्ति, अन्तिमः निर्णयः कः गोपयति तथा गोपायति इति द्वयोः अपि रूपयोः साधुत्वम् अस्ति वा? आम् अस्ति। गोपायति इति रूपम् अपि साधु, गोपयति इति रूपम् अपि साधु। अद्य आदित्यः मकरं संक्रामति। सर्वेभ्यः मकरसंक्रमणस्य हार्दाः शुभाशयाः। So there is a question, can you say something about Sarvadhatuka and Ardhadhatuka Lakara Rupani? So I'm not clear what Rupani you are talking about, but Sarvadhatuka Lakaras, the 4 Lakaras, Lat Lakara, Lot Lakara, Lang Lakara and Vidhiling Lakara, these 4 Lakaras which you typically learn in your beginner classes are called Sarvadhatuka Lakaras. The others are called Ardhadhatuka Lakaras. These are not like grammatical terms. Sarvadhatuka Pratyaya and Ardhadhatuka Pratyaya are grammatical terms. But Dr. Pushpa Dikshita has also extended these terms for Lakaras. So we use these terms for Lakaras and we say Sarvadhatuka Lakara versus Ardhadhatuka Lakara. The reason these Lakaras are classified like this is because their forms differ. So Gana Vikaranam, like ya or shnu, shna and so on, this appears only in the Sarvadhatuka Lakara. Idagama appears only in the Ardhadhatuka Lakara. So I think those who have studied a little bit of Tinganta Prakriya would know Sarvadhatuka and Ardhadhatuka Lakara. I do not think it is necessary for your Bhashapaka course to know about Sarvadhatuka and Ardhadhatuka. You just need to know that these 4 Lakaras belong to one bucket and remaining 6 belong to another bucket. Okay. So there is a question to me that can you please explain this last line again? Yes, obviously I can explain this last line again. इदित्वात् निजभावे दंशति इत्युक्ते दंश इति चुरादिगणस्य यः धातुः अस्ति सः इदित् अस्ति। चुरादिगणस्य धातु विद्यमानः इत्संज्ञकः इकारः णिज् विकल्पं बोधयति। अतः इदित्वात् णिज् प्रत्ययस्य अभावे दंशति इति रूपम् इति आशयः। आकुस्म्यम् आत्मनेपदम् इति आत्मनेपदं किमर्थं न प्रवर्तते इति चेत् आकुस्म्यम् आत्मनेपदम् इति णिच् संयोगे नैव
इति तत्र व्याख्यातृभिः स्पष्टीक्रियते। अतः आकुस्मियम् आत्मनेपदम् इति सिद्धान्तः निजभावे न प्रवर्तते, अतः परस्मैपदे रूपं भवति। तर्हि तत्र नकारस्य लोपः किमर्थं न भवति इति चेत् संज इति धातुः, सो संज इति धातुः भ्वादिगणे विद्यते। संज स्वञ्ज अपि भ्वादिगणे विद्यते, अतः द्वौ अपि धातुः अत्र भ्वादिगणे एव स्तः, अतः तत्संयोगेन दंश इति धातुः अपि भ्वादिगणे एव भवेत्। अतः एतत् सूत्रं भ्वादिगणस्य धातूनां विषये एव अस्ति। दंश संज स्वञ्जां शपि, सो इट्स क्लियरली रिटन, एते भ्वादिगणस्य धातवः, तत्र चुरादिगणस्य धातोः निर्देशः नास्ति, अतः नकारलोपः अपि न भवति, दंशति इत्येव रूपं सिद्ध्यति। So this is in a different context upadhayascha. So in Siddhanta Kaumudi lots of things are out of context. So in upadhayascha he basically somewhere this part akusmi atmane padinam hitsanni yogeneva. This is what I quoted from Siddhanta Kaumudi. कहा इदित् धातु इति कः अर्थः, यस्मिन् धातौ इकारः इत्संज्ञकः अस्ति तस्य इदित् इति निर्देशः क्रियते। इत् प्लस इत् इदित्। समापयामः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्।